षष्टितमः सर्गः त्रिशङ्कुस्वर्गः तपोबलहतान् कृत्वा वसिष्ठान् समहोदयान् ऋषिमध्ये महातेजा विश्वामित्रोऽभ्यभाषत अयमिक्ष्वाकुदायादस्त्रिशङ्कुरिति विश्रुतः धर्मिष्ठश्च वदान्यश्च माञ्चैव शरणं गतः स्वेनानेन शरीरेण देवलोकजिगीषया यथायं स्वशरीरेण स्वर्गलोकं गमिष्यति तथा प्रवर्तितां यज्ञो भवद्भिश्च मया सह विश्वामित्रवचः श्रुत्वा सर्व एव महर्षयः ऊचुः समेत्य सहिता धर्मज्ञा धर्मसंहितम् अयं कुशिकदायादो मुनिः परमकोपनः यदाह वाचनं सम्यग् एतत् कार्यन्न संशयः अग्निकल्पो हि भगवान् शापं दास्यति रोषितः तस्मात् प्रवर्त्यतां यज्ञः सशरीरो यथा दिवं गच्छेदिक्ष्वाकुदायादो विश्वामित्रस्य तेजसा यथा प्रवर्तितां यज्ञः सर्वे समधितिष्ठत एवमुक्त्वा महर्षयश्चक्रुः तास्ताः क्रियतास्तदा याजकश्च महातेजा विश्वामित्रो भवत्कृतौ ऋत्विजश्च अनुपूर्व्येण मन्त्रवन्मन्त्रकोविदाः चक्रुः सर्वाणि कार्याणि यथा कल्पं यथा विधि ततः कालेन महता विश्वामित्रो महातपाः चकारावाहनं तत्र भागार्थं सर्वदेवताः नाभ्यागमंस्तदा हूता भागार्थं सर्वदेवताः ततः क्रोधसमाविष्टो विश्वामित्रो महामुनिः स्तुरुवमुद्यम्य सक्रोधस्त्रिशङ्कुमिदमब्रवीत् पश्य मे तपसो वीर्यं स्वर्जितस्य नरेश्वर येष त्वां सशरीरेण नयामि स्वर्गमोचसा दुष्प्रापं स्वशरीरेण दिवं गच्छ नराधिपा स्वार्जितं किञ्चिदप्यस्ति मया हि तपसः फलं राजन् स्वतेजसा तस्य सशरीरो दिवं व्रज उक्तवाक्ये मुनौ तस्मिन् सशरीरो नरेश्वरः दिवं जगामकाकुत्स्थ मुनीनां पश्यतां तदा देवलोकगतं दृष्ट्वा त्रिशङ्कुं पाकशासनः सह सर्वैः सुरगणैरिदं वचनमब्रवीत् त्रिशङ्को गच्छ भूयस्त्वं नासि स्वर्गकृतालयः प्रापहतो मूढ पतभूमिमवाक्षिराः एवमुक्तो महेन्द्रेण त्रिशङ्कुरपतत् पुनः विक्रोशमनस्त्राहीति विश्वामित्रं तपोधनं तच्छ्रुत्वा वचनं तस्य क्रोशमानस्य कौशिकः क्रोधमाहारयत्तीव्रं तिष्ठ तिष्ठेति चाब्रवीत् ऋषिमध्ये स तेजस्वी प्रजापतिरिवापरः सृजन् दक्षिणमार्गस्थान् सप्तर्षिणपरान् पुनः नक्षत्रमालामापरामसृजत् क्रोधमूर्छितः दक्षिणादिशमास्थाय मुनिमध्ये महातपाः सृष्ट्वा नक्षत्रवंशं च क्रोधेन कलुषीकृतः अन्यमिन्द्रं करिष्यामि लोको वा स्यादनीन्द्रकः देवतान्यपि सक्रोधात् सृष्टं समुपचक्रमे ततः परमसम्भ्रान्ताः षष्टिसङ्घाः सुरासुराः विश्वामित्रं महात्मानमूचुः सानुनयं वचः अयं राजा महाभागा कुरुशापपरीक्षितः सशरीरो दिवं यातु नार्हत्येव तपोधन तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवः अब्रवीत्सु महद्वाक्यं कौशिकः सर्वदेवताः सशरीरस्य भद्रं वस्त्रिशङ्कोरस्य भूपतेः आरोहणं प्रतिज्ञाय नानृतं कर्तुमुच्छहे स्वर्गोऽस्तु सशरीरस्य त्रिशङ्कोरस्य शाश्वतः नक्षत्राणि च सर्वाणि मामकानि ध्रुवाण्यथा यावल्लोका धृष्यन्ति तिष्ठन्त्वेतानि सर्वशः मत्कृतानि सुराः सर्वे तदनुज्ञातुमर्हथ एवमुक्त्वा सुराः सर्वे प्रत्यूचुः मुनिपुङ्गवम् एवं भवतु भद्रन्ते तिष्ठन्त्वेतानि सर्वशः गगने तान्यनेकानि वैश्वानरपथात् बहिः नक्षत्राणि मुनिश्रेष्ठ तेषु ज्योतिषु जाज्वलम् अवाक्षिरास्त्रिशङ्कुश्च तिष्ठत्वमरसन्निभः अनुयास्यन्ति चैतानि ज्योतिंषि नृपसत्तमम् कृतार्थं कीर्तिमन्तं च स्वर्गलोकगतं तथा विश्वामित्रस्तु धर्मात्मा सर्वदैवैरभिष्टुतः ऋषिमध्ये महातेजा बाडमित्येव देवताः ततो देवा महात्मानो मुनयश्च तपोधनाः जग्मुर्यथागतं सर्वे यज्ञस्यान्ते नरोत्तमा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये बालकाण्डे त्रिशङ्कुस्वर्गो नाम षष्टितमः सर्गः।